टिके हाथ काढिबे टिके हाथ काढिबे टिके हाथ काढिबे वेदं सर्वं जद्भूतं तदभाव्यं संसार मध्ये व्यापी जगत बाड़ी हाथ काढिले पड़न नहीं माने हाथ काढे हां तळे रखंतु हाथ पादौर्धं उदैते पुरुषः पादोस्य हाववत्पुनः ततो विश्वं जगत्रामश्चासननसने जलये ग्रंथ पुण्यमये इति पंचदश पुरुषं ददतो गणनागल्पयल्ला मुखं किमस्य मुरुपादमुच्यते ब्राह्मणस्य मुखं बाहुराजन्यकृतः रत्तदस्य तदवैश्वरजायत आभ्यां मासिदं दरिक्षणोऽसिष्णत्योः समवर्तत भ्यां पुमर्दितः तथा लोकान् अकल्पयन्नः हरिः ओं ॐ तदिश्रावणो गारिसंविष्णो रसस्ववादिनः सुरभिणो मुखाकरत् प्रणयाय योऽसितारिसत्तः हरिः ॐ ॐ गङ्गाक्षापरिरेवापयोऽस्मि नर्मदा जले सुनापितोऽस्मि मया देवतथा शान्ति कुरुष्वमे ॐ श्रीं कृष्णाय गोविन्दाय गोविन्दवल्लभाय ब्रह्मपाणाय दधिस्नानं समर्पयामि नमो नमः हरे ओं अकारितं जितनो रसस्ववादिनः सुरभिनो मुखाकरप्रणयाय ज्योतितारिसत्तः हरे ओं श्रीं कृष्णाय गोविन्दाय गोविन्दवल्लभाय ब्रह्मपाणाय नमो नमः स्नापयामि
Bhavani